नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यवाङ्मयस्य महानाटकम् इति नाटकस्य 42 भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं विधास्यामः। महानाटकं कीदृशं काव्यं भवति? दृश्यकाव्यं। महानाटकस्य रचयिता कः? हनुमान्। अधुना कति अंकात्मकं महानाटकम् उपलभ्यते? 14 अंकात्मकम्। हनुमन्नाटके कति अंकाः सन्ति? 10 अंकाः। हनुमतः पितुः नाम किं? पवनः। महानाटकं कीदृशाभिनययोग्यं नाटकं भवति? अनभिनययोग्यम् अभिनयशून्यं वा भवति? किमर्थं हनुमन्नाटकम् अभिनययोग्यं न भवति? श्रव्यमयत्वात्। कस्य कवेः उदयात् पद्यसाहित्यस्य उदय स्वाभाविकरूपं च त्यक्त्वा पाण्डित्यप्रचारो अभवत्। भारवेः कस्य कवेः आगमनेन पद्ये भासितरूपमपास्य गद्ये पाण्डित्य पदवी स्वीकृता। बाणभट्टस्य कस्य कवेः आगमनेन नाट्ये नाटकीयता दुष्कृत्य केवलं काव्यात्मकता उररीकृता भवभूतेः। हनुमन्नाटकस्य स्मरणं कः काव्यलक्षणकाराः अकरोत्? आनन्दवर्धनः ध्वन्यालोके यथा कामं तस्य स्वरूपं यत् वा तद्वा स्यात् स हि हनुमन्नाटकगतम्। धिक् धिक् सक्रजितम् इति पद्यम् आनन्दवर्धनः धिक्कारस्थाने न्यक्कारत्वेन कस्मिन् ग्रन्थे अस्मिन् नाम कस्मिन् उद्योते अस्मरत्? ध्वन्यालोके तृतीयोद्योते अस्मरत्। न्यक्कार इति श्लोकम् आनन्दवर्धनः कस्य ध्वनिरुदाहरण प्रसंगे सस्मार? तृतीयोद्योते अलक्ष्यक्रम व्यंग्यध्वनि प्रसंगे। हनुमन्नाटकस्य कति संस्करणानि उपलभ्यन्ते? 2। हनुमन्नाटकस्य द्वयोः संस्करणयोः नाम किम्? नंबर 1 दामोदरमिश्र संकलितं संस्करणं 14 महानाटकमुच्यते यत्र 579 श्लोकाः सन्ति। दामोदरमिश्र संकलिते महानाटके कति श्लोकाः सन्ति? 579। मधुसूदन मिश्र संकलितं हनुमन्नाटकं संस्करणं 2 भवति। अस्मिन् हनुमन्नाटक संस्करणे कति श्लोकाः सन्ति? 791 श्लोकाः सन्ति। दामोदरमिश्रः महानाटक विषये किम् अवादीत्? रचितमनिलपुत्रेणाथ वाल्मीकिनाब्धौ निहितममृतबुद्ध्या प्राङ्महानाटकं यत् सुमति नृपति
भोजे नोद्धृतं यत्क्रमेण प्रथित भवतु विश्वं मिश्रदामोदरेण इति मधुसूदन मिश्राः हनुमन्नाटक विषये किम् अभाणीत्। एष श्रील हनुमता विरचिते श्रीमन्महानाटके वीरश्रीयूत रामचंद्र चरिते प्रत्युद्धृते विक्रमे मिश्र श्री मधुसूदनेन कविना संदर्भ्य सज्जीकृते स्वर्गारोहण नामकोत्र नवमो अंकः पूर्णे एवेत्यशौ। विश्वनाथ कविराजाः महानाटकस्य विषये किम् अवोचत्। दशांकं महानाटकम्। राजशेखराः महानाटके कति अंकाः भवन्ति इति बालचरिते अब्रवीत्। दशांकाः। अलंकारिकाः कः सर्वप्रथमं महानाटकस्य लक्षणम् अकरोत्। कविराज विश्वनाथः साहित्यदर्पणे महानाटक हनुमन्नाटक इत्यनयोः मध्ये कति पद्यानि साम्यत्वं भजन्ते। 337। हनुमन्नाटकम् अथवा महानाटकम् हनुमान् किमर्थं प्रणयिषीत्। रामस्मृत्यर्थं तथा रामविनोदाय। समुट्टङ्कितं हनुमन्नाटकं कस्य तले आसीत्। पाषाणतले। हनुमन्नाटकं वीक्ष्य वाल्मीकिः किम् अचिन्तयत्। हनुमता रचितं रामायणं दृष्ट्वा को मद्रामायणे श्रद्धां विधास्यति इति नैरास्यभावं प्रदर्शितवान्। हनुमन्तं हनुमन्नाटकं समुद्रे क्षेप्तुं कः अब्रवीत्। वाल्मीकिः। वाल्मीकेः आदेशेन कः शिलोट्टङ्कित रामायणशिलां समुद्रे न्यक्षिपत्। हनुमान्। मधुसूदन मिश्रानुसारेण हनुमन्नाटकं कः प्राकाशितवान्। विक्रमादित्याः। दामोदर मिश्रानुसारेण हनुमन्नाटकं कः प्राकाशयत्। भोजदेवाः। हनुमन्नाटकस्य कथावस्तु कः कस्मिन् ग्रन्थे सस्मार। बल्लालसेनाः भोजप्रबन्धे। हनुमन्नाटके कियत्पर्यन्ता कथा आलोचिता। दशरथवर्णनायाः आरभ्य रामाभिषेकपर्यन्ता कथा आलोचिता। हनुमन्नाटके का भाषा नास्ति। प्राकृतभाषा। हनुमन्नाटके कस्य पात्रस्य अभावः दृश्यते। विदूषकस्य पात्रस्य। गेयं कस्मिन् नाटके दृश्यते। हनुमन्नाटके अथवा महानाटके। हनुमन्नाटकम् हनुमन्नाटके कः वर्णनात्मकांशः स्वल्पः दृश्यते। गद्यभागाः। अद्य एतावत् पर्यन्तं 42 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 43 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।